हरिः ॐ लक्ष्मीनाथसमारम्भां नाभ्यामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे मुकुन्दप्रियाम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगन्गुरुं श्रीनृसिंहद्वादशनामस्तोत्रमन्स्तोत्र हरिः ॐ अस्य श्रीनृसिंहद्वादशनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः लक्ष्मीनृसिंहो देवता श्रीनृसिंह प्रीज्यते जपे विनियोगः प्रथमं तु महाज्वालो द्वितीयं ओग्रकेसरी तृतीयं वज्रद्रंष्टस्य चतुर्थं तु विशारदः पंचमं नारसिंहस्य षष्ठकश्यपवर्धनः सप्तमो यातहन्ताचाष्टमो देववल्लभः नव प्रह्लादवरदो दशमो सहस्त्रकः एकादशो महारुद्रो द्वादशो दारुणस्थल द्वादशैतालिरामानि नृसिंहस्य महात्मनः मंत्रराजयति ज्ञातं सर्वपापविनाशनं क्षयपस्मारकुष्ठादितापज्वरनिवारणं राजद्वारे महाघोरे सङ्ग्रामे सुजलान्तरे गिरिगह्वरे अरण्ये व्याघ्रे व्याघ्रचोरमयाधीशु रणे च मरणे चैव समधं परमं शुभं शतमावक्तु यज्ञसमस्यते व्याधिबन्धना आवक्ते तत्सहस्रं भवते वाञ्छितं फलम् इति श्रीनृसिंहद्वादशनामस्तोत्रं सम्पूर्णम्।